नमस्ते भगिनी। नमस्ते भगिनी। ओम श्री गुरुभ्यो नमः। ओम श्री गणेशाय नमः। ओम श्री सरस्वत्यै नमः। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अथ द्वात्रिंशत्तमं दशकं मत्स्यावतारवर्णनम्। पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तोऽद्यतकाण्डकल्पे निद्रोन्मुखब्रह्ममुखाद्धृतेषु वेदेष्वदित्सः किल मत्स्यरूपम् सत्यव्रतस्य द्रमिलाधिभर्तुः नदीजले तर्पयतस्तदानीम् कराञ्जलौ सञ्ज्वलिताः कृतिस्त्वम् अदृश्यथा कश्चन बालमीनः क्षिप्तं जले त्वाञ्चकितौ विलोक्य निन्येऽम्बुत्पात्रेण मुनिस्वगेहं स्वल्पैरभोभिः कलशीञ्च कूपं वापीं सरश्चानशिषे विभो त्वं योगप्रभावात् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्टो मुना कल्पदिदृक्षुमेनं सप्ताहमास्वेति वदन्नयासीः प्राप्ते त्वदुक्ते हनिवारिधार परिप्लुते भूमितले मुनीन्द्रः सप्तऋषिभिः सार्धमपारवारिण्युत्क्षूणमानः शरणय्ययौ त्वाम् धरान्त्वदादेशकरीमवाप्तां नौरूपिणीमारुरुहुस्तदा ते तत्कम्पकम्प्रेषु च स्तेषु भूयः त्वमम्बुधेरा विरभूर्महीयान् झषाकृति योजनलक्ष्य दीर्घां दधानमुच्चैस्तरतेजसन्त्वां निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणिम्बबन्धुः आकृष्टनौकी मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परञ्चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपन्तं वैवत्स्वताख्यं मनुमादधानः क्रोधाद्धयग्रीवमभिद्रुतो भूः स्वतुङ्गशृङ्गः शतवक्षसन्तं निपात्य दैत्यन् निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे ददानः प्रभञ्जनागारपते प्रपायाः नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। Very good, Bhagini. Uttamam. Only one. Okay, 8.1. आकृष्टनौको मुनिमण्डलाय Yes. You said Krishna okay Munimandalaya. Now the flow. Now it's okay. धन्यवाद भगिनी. नमस्ते भगिनी. नमस्ते भगिनी। अथ द्वात्रिंशत्तमं दशकं मत्स्यावतारवर्णनम्। पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तोऽद्यतकाण्डकल्पे निद्रोन्मुखब्रह्ममुखाधृतेषु वेदेष्वधित्स किल मत्स्यरूपम्
सत्यव्रतस्य द्रमिलाधिबद्धुः भत्तुः नदीजले तर्पयतस्तदानीं कराञ्जलौ सञ्ज्वलिताकृतिस्त्वम् अदृश्यथाः कश्चन बालमीनः क्षिप्तञ्जले त्वाञ्चकितौ विलोक्य निन्येम्बुपात्रेण मुनिस्वगेहं स्वल्पैरहोभिः कलशीञ्च कूपं वापीं सरश्चानसिषे विभो त्वम् योगप्रभावाद् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्टो मुना कल्पदि दृक्षुमेनं सप्ताहमास्वेति वदन्नयासीः प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिन् युद्घूर्णमानः शरणय्ययौ त्वाम् धरान् त्वदादेशकरीमवाप्तां नौरूपिणी मारुरुहुस्तदाते तत्कम्पकम्प्रेषु च तेषु भूयः त्वम् अम्बुधेराभिरभूर्महीयान् झषाकृति योजनलक्षदीर्घां दधानमुच्चैस्तरतेजसन् त्वां निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणिं बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परं चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपन्तं वैवस्वताख्यम् अनुमादधानः क्रोधाद्धयग्रीवमभिद्रुतो भूः स्वतुङ्गशृङ्गक्षतवक्षसन्तं निपात्य दैत्यन्निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे दधानः प्रभञ्जनागारपते प्रपायाः नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते Okay, Bhagini, I didn't find any mistakes. Thank you, Bhagini. Namaste, Bhagini. नमस्ते भगिनि। अथ त्वात्रिंशत्तमं दशकं मत्स्यावतारवर्णनं पुरा हयग्रीवमकासुरेण षष्ठान्तरान्तोऽत्यतकाण्ठकल्पे नेत्रोन्मुखब्रह्ममुखाधृतेषु वेतेष्वधिसः किल मत्स्य रूपम् सत्यव्रतस्य त्रमिलादिभर्तुः नतीजले तर्पयदत्तथानीं कराञ्जलौ सञ्ज्वलिदाकृतिस्त्वम् अदृश्यता कश्चन पालमीनः क्षिप्तञ्जले त्वां सकितौ विलोक्य निन्योऽम्बुपात्रेण मुनिस्वकेहं स्वल्पैरहोभिः कलशीञ्च कूपं वापिं सरच्छानशिषे विभो त्वं योगप्रभावात् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्ठो मुना कल्पदिदृक्षुमेनं सप्तागमास्वेति वदन्ययासीः प्राप्ते त्वदुक्देहनिवारिधारा परिप्लुते भूमिदले मुनीन्द्रः सप्तर्षिभिः सातमपारवारिणी यत्कूर्ममानश्चरणय्ययौ त्वां तरां त्वदादेशकरीमवाप्तां नौरूपिणी मारुरुहुस्तदा ते तत्कम्बकम्प्रेषु च तेषु भूयः त्वमम्बुधेराविरभूर्महीयान् जशाकृत्यै योजनलक्षदीर्घां
तथा नमुच्चैस्तर तेजसन् त्वां निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वदुङ्गशृङ्गे तरणिं भवन्तुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नुर्वरेण तेन ज्ञानं चोपदिशन्नचारीः कल्पावतौ सप्तमुनीन् पुरोवत् प्रस्ताभ्य सत्यव्रतभूमिपन्तं वैवस्वताख्यम् अनुमातथानग क्रोधात्ययग्रीवमपितृतो भूः स्वतुङ्गशृङ्गशतवक्षसं तं निबात्य दैत्यन् निगमान् गृहीत्वा विरिञ्चये प्रीतहृते तथानग प्रभञ्जनाकारपते प्रभायाः नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते. Very good, very good. It's a lot of improvement. Can you say the 3.2? 3.2, yeah. निन्येम्बु पात्रेण मुनिस्वकेहम् 4.2 Bagni? नीतस्ततस्त्वं मुनिना पयोधिम् 3 and 4. Oh, sorry, 4 and 5 Bagni. 4 and 5. What? No, 4 and 5 combined Bagni. You try. You 5, want? sorry, 5.4 and 5. 5.3 and 4. I'm sorry. सप्तर्षिभिः सार्धमपारवारिणी युत्कूर्णमान Varini is the reason. Varin Yudgurnama. वारिणी Varini. That's what they said, Bagni. Because Sapta Rishibhe Sadham Apara Varin Yudgurnamana Sharanaya Yavutvam. सप्तर्षिभिः सार्धमपारवारिणी Varini கிடையாது Bagni. Varini युत्कूर्ममानस् யுத் Variniya. நீ மூணு நீ இருக்குமா வாரிணி நோ வாரின் வாரின் Varin Bagni. வாரின் Vari சப்த ரிஷிபிः சார்த்தமபார வாரின் யுத்கூர்ணமான சரணை யயௌ துவாம். என் புக்ல நீ இருக்கு பகினி வாரிணி Varin. Maybe like they are splitting the one here. Fourth, third and fourth pada combined Bagni. Varin Yudgurnamana. In Nakara. Varin. வாரின் யுத்கூர்மமான. ஓகே Yudgurnamana. ஓகே 6.1 also. Say that one more time. दरान्त्वदादेश करीमवाप्तां नौरूपिणी मारुरुस्तथा ते. That's okay. 7.4 Bagni. त्वत्तुङ्गशृङ्गे तरणिं बबन्तुः 1 and 4 Bagni. 10.1 and 4. स्वदुङ्गशृङ्ग शतपक्षसं तं But the sun tan in nakarama. I am hearing it im makara. Vaksha sun tam. I am telling in only Bagni. Vakshasantam. Okay Bagni. Vakshasantam. Then last one. Prapanjanakara pade prapayaha. Prabha. Last time bhayaha and saying prabha. Prabha. Okay. Dhanyawad Bagni. Thank you Bagni.